वन्दे वन्दारु नन्दकन्दलम् अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरे लकभूषणमाश्रयन्ती भृङ्गाङ्गमेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल मुग्धा मुहिर्विधति वदने मुरारे प्रेमत्रपाप्रनिहितानि गतागतानि मालादृशोर्मधुकरीव माहोत्पलेय सा मे श्रियं दिशतु सागरसम्भवायः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपक्षनेत्रम् भूत्यैभवेन्मम भुजङ्गशयाङ्गनाय बह्वन्तरे मधुचितः श्रितकौस्तुभेय हारावलीव हरिनीलमयी विभाति कामप्रधा भगवतोऽपि कटाक्षमाला कल्याणमामवतु मे कमलालयाय कालाम्बुदालिललितोरसि कैटभारे धाराधरे स्फुरति या तटिदङ्गनेवा मातुः समस्तजगतां माहनीयमूर्तिः भद्राणि निशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः खलु यत्प्रभावत् माङ्गल्यभाजिमधुमातिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्थ मन्दालसञ्च मकरालयकन्यकायाः विश्वामरेन्द्रपदविभ्रमधानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दिवरोदरसहोदरमिन्दिराय इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टा पुष्टिं प्रशिष्ट मम पुष्करविष्टरायः दद्याधयानुपवनो द्रविनाम्बुधारमस्मिन्न किञ्चन विहङ्गशिशो विशन्ने दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणय ना निनय नाम्बुवाः गीदेवतीतगरुड्वजसुन्दरीति शाकाम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु वायै रत्यै नमोऽस्तु रमणीयगुणार्नवायै शक्त्यै नमोऽस्तु शतुपत्रनिकेतनायै पुष्टै नमोस्तु वल्लभायै। नमोस्तु नालिकनिभावनायै नमोस्तु जन्मभूम्यै। नमोस्तु सोमामृतसोदराय नमोस्तु ना... वल्लभायै नमोस्तु हेमाम्बुजपीठकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु शारङ्गायुधवल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णुरुरसिस्थितायै नमोस्तु लक्ष्मै कमलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु कान्त्यै कमलेक्षनायै, नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरर्चिताय नमोस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वन्द्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसै त्वा भजे सरसिजनिलये सरोजहस्ते शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुकावसृष्ट स्वर्वाहिनी विमलचारुजल्लप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथगृहिणीम् अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वम् करुणा पुरान्तरङ्गितैरपाङ्गै अवलोकय माम किञ्चना प्रथमं पात्रमकृतिमं दयाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् यीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभावि ताशया भवन्ति ते भुवि सुवर्णधारस्तोत्रं यच्चङ्कराचार्यनिर्मितं त्रिसन्ध्यं ह्यप्पट्टे नित्यं स सा कुबेरसमो भवेत् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्य पादशिष्यस्य श्रीमच्छङ्करभगवत कृतौ कनकदारस्तोत्रम् सम्पूर्णम्